श्री गायत्री स्तोत्रम्। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुश्शाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च। मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता। मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुश्शाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च। मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता। मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुश्शाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता। मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुःसामविद्याश्च अर्थवाग्निरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता। मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुःसामविद्याश्च अर्थवाग्निरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा पितरो नागस्याङ्गश्च गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च। त्वमेव पञ्चभूतानि। तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी। अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रके मले। ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्ड व्यापिनी ब्रह्मचारिणी। नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षादुद्रस्त्वमिन्द्रदेवता। मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः। पूषार्यमा मारुस्त्वांश ऋषयोऽपि मुनीश्वरा। पितरो नागस्याङ्गस्य गन्धर्वाशरसां गणः। रक्षो भूतपिशाचाक्ष त्वमेव परमेश्वरी। ऋग्यजुःसाम विद्याश्च अर्थवाग्निरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः। पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। तत्सद्ब्रह्मस्वरूपा त्वं किंचित् सत्सदात्मिका। परात्परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रकालात्मिके नित्ये कालरात्रि स्वधेश्वरे। स्वाहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराध सहस्राणि त्वौ सत्कर्म सतानि च मत्तो जातानि देवेशि त्वं क्षमस्व दिने दिने। इति श्री गायत्री स्तोत्रं सम्पूर्णम्।